ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ତମେ ଯାଉଛ କାହିଁ? ତମର ତ କାହିଁ ଆସିବ? ତମେ ତ କାହିଁ ହରି ବୋଲ ପକଉନ? ମୁଁ କହିଲି, ମୁଁ ଜନ ଭାଇ କାହିଁ ହରି ବୋଲ ପକଉଛନ୍ତି? ହରି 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 ବୋଲ, ହରି ହରି ବୋଲ। କସ୍ତୁରୀ ତିଳକಂ ଲଲାଟ ପଟଳେ ବକ୍ଷସ୍ଥଳେ କୌସ୍ତୁଭ ନାସାଗ୍ରେ ବରମୌକ୍ତିକಂ କରତଳେ ବେଣୁକରେ କଙ୍କଣ ସର୍ବାଙ୍ଗେ ହରିଚନ୍ଦनं ସୁଲଳିତಂ କଣ୍ଠେ ଚ ମୁକ୍ତାବଳୀ ଗୋପସ୍ତ୍ରୀ ପରିବେଷ୍ଟିତା ବିଜୟତେ गोपालचूडामणिः। ॐ नमः। अथो पञ्चदशोऽध्यायः श्रीपुरुषोत्तमयोगः। श्रीभगवानुवाच। ऊर्ध्वमूलमधस्ताकमस्मत्थं प्राहुरत्यय छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसुता पुराणी हरि बोल, हरि हरि बोल, हरि हरि बोल। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि भुञ्जानं वा गुणान्वितौ न मूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैन पश्यन्तात्मानवस्तु गामा विश्वच भूतानि धारयामि हमोयसा उष्णामि चौषधि सर्वा सोमवत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानस्तमायुक्ता भजवन्यं चतुर्विधा सर्वश्च चाहं हृदि सन्निविष्टो मतस्मति ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेद चाहं स सर्वविभजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तो मया नघ एतद्बुद्ध्या बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्नाम पञ्चदशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। कृष्णार्पणमस्तु।